अभिवादये, अहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। पश्चिमैशिया क्षेत्रे शान्तिपरा संभावना समागता। संयुक्तराज्यामेरिका देशस्य राष्ट्रपतिः ट्रम्प इत्येषः घोषितवान् ईरान देशम् आलक्ष्य सप्ताहद्वयं यावत् नैव भविष्यति संघर्षपरम् आक्रमणम्। असौ उक्तवान् स्वीयानि सकलान्यपि सैन्यलक्षणानि अवाप्तवान् संयुक्तराज्यामेरिका देशः। ईरान देशेनापि अस्थायी युद्धविराम घोषणा विषये प्रकाशिता सहमतिः। ईरान देशस्य विदेशमन्त्री उक्तवान् ईरान देशं विरुध्य आक्रमणानि निरुद्धानि स्युः चेत् नैव करिष्यामः प्रत्युत्तरपरम् आक्रमणं। तावत् आगामिनं सप्ताहद्वयं यावत् उद्घटितं भविष्यति स्ट्रेट ऑफ हॉर्मुज़ इत्याख्यः मार्गः। असम, केरलं, पुदुच्चेरी इत्येतेषु स्थलेषु आयोजयिष्यमाणेभ्यः विधानसभा निर्वाचनेभ्यः अन्तिमचरणे सन्ति सज्जताः। सुदृढ सुरक्षायाः प्रकल्पपुरस्सरं राज्यत्रये अपि श्वः एकस्मिन् एव चरणे भविष्यति मतदानम्। प्रशासनेन प्रदत्तः आदेशः। 5 किलो भारयुतस्य वातीन्धनस्य विक्रयणं स्यात् द्विगुणितं। तैल गैस् इत्यादीनामपि प्रदत्तवान् आपूर्तिपरम् आश्वासनम्। नववित्तवर्षस्य प्रथममौद्रिकनीतेः अद्य समाचरिता स्यात् घोषणा। पश्चिमैशिया संघर्षमध्ये रेपो रेट EMI इत्येतयोः अस्ति समेषां दृष्टिः। अपि च ऋतुविज्ञानविभागेन आगामी दिनत्रयं यावत् देहली, पंजाबोत्तर प्रदेशोत्तराखण्ड, मणिपुरेषु तीव्रवायुपरा नारङ्गवर्णीया सञ्चेतना अस्ति प्रकाशिता। तत्रैव बिहार, झारखण्ड, सिक्किम स्थलेषु अपि अद्य मेघगर्जना पुरस्सरं भवितुं शक्नोति वृष्टिः। अथ वार्ताः विशदय। RBI अर्थात् भारतीय रिजर्व बैंक इत्येषः अद्य द्वैमासिकमौद्रिकनीतेः घोषणां कुर्यात्। वित्तीयवर्षस्य 26-उत्तर-2000 27-उत्तर-2000 प्रथमोपवेशनस्य अनन्तरं रिजर्व बैंक इत्येतस्य अध्यक्षः संजय मल्होत्रा इत्येषः प्रातः 10 वादने मौद्रिकनीतिसमितेः निर्णयान् प्रकाशयेत्। अवधेयमस्ति यत् मौद्रिकनीतिसमितेः 6 सदस्याः सोमवासरात् एव प्रमुखेषु प्रकरणेषु विचारं कुर्वन्ति। विशेषज्ञानाम् अनुसारं पश्चिमैशिया संघर्षमध्ये आयोजिते मौद्रिकनीतिगते समीक्षोपवेशने रेपो निक्षेपमितिः प्रतिशतं 5.52 मितं स्थापयितुं शक्यते। इंदिरा गांधी राष्ट्रीय मुक्त विश्वविद्यालयस्य अर्थात् IGNOU इत्येतस्य 39तमः दीक्षान्तसमारोहः आयोजितं गतः। एतस्मिन् दीक्षान्तसमारोहे विश्वविद्यालयस्य भूयोपि 3 लक्षसंख्याकेभ्यः छात्रेभ्यः उपाधिप्रमाणपत्राणि प्रदत्तानि, येषु 82 संख्याकाः PhD इति विद्यावारिध्युपाधयः अपि सम्मिलिताः सन्ति। तावत् उपराष्ट्रपतिः CP राधाकृष्णन् दीक्षान्तसमारोहे मुख्यातिथित्वेन सम्मिलितः। तत्र हि असौ प्रतिभावद्भ्यः छात्रेभ्यः स्वर्णपदकैः सम्मानितं कृतवान्। देहल्याः उपराज्यपालः तरणजीत सिंह संधु अपि अत्रावसरे समुपस्थितः। असौ उक्तवान् यत् उच्चशिक्षायाः प्रत्येकस्मिन् क्षेत्रे IGNOU इत्याख्यः महत्त्वपूर्णां भूमिकां निभालयति विश्वविद्यालयः इति। Today we are witnessing the advancement of new technologies
and we can integrate these technologies with education to enhance both teaching and learning experiences. The institutions such as IGNOU AI can enhance distance education by improving student support services and providing personalized learning recommendations. I am sure that we will be adopting it as we are adopting all the new technologies in the fastest way. It can also help the evolution, giving timely feedback to the learners. At the same time, we should ensure accountability and use these technologies responsibly. That is more important. केन्द्रीय गृहमंत्री अमित शाह असम राज्यस्य हेलाकाण्डी इति स्थले नैर्वाचनिक प्रचार समये कांग्रेस दले आरोपं ख्यापयन् कथितवान् यत् कांग्रेस दलेन नैकानि वर्षाणि यावत् अवैध प्रवेशकाणां मुख्यद्वारयुतम् असम राज्यं निर्मितं येन विविधाः जनपदाः प्रभाविताः अभवन्। एतदनु असौ राज्ये भाजपा इत्येतस्य प्रशासनं संघटयितुम् अपि जनेभ्यः आग्रहं कृतवान्। पार्टी ने सालों तक असम को घुसपैठ का मुख्य द्वार बनाया। असम के 9 जिले घुसपैठिया बहुल हो गए। मैं आज हेलाकांडी की इस पवित्र भूमि से कहकर जाता हूं, ये भारत की भूमि है और ये कोई धर्मशाला नहीं है, ये भारत है। भारतीय जनता पार्टी की सरकार चुन चुन कर घुसपैठियों को निकालने का काम करेगी। जयपुरे आयोजिते पश्चिमवर्तीगते क्षेत्रीय कृषि सम्मेलने केन्द्रीय कृषि मंत्री शिवराज सिंह चौहान कृषकाणां कल्याणपरां वार्तां अथ कृषि क्षेत्रस्य प्रबलतां समाश्रित्य महत्वपूर्णाः वार्ताः कथितवान्। असौ कथितवान् यत् अन्नदातारः कृषकाः अस्मत्कृते जीवनदातारः सन्ति। अथ प्रधानमन्त्रिणः नरेन्द्र मोदिनः मार्गदर्शने प्रथमवारम् एतादृशानां क्षेत्रीय सम्मेलनानां शुभारम्भः राजस्थानस्य वीरधरातः अभवत्। कृषि संकल्प अभियान के लिए हर राज्य को वैज्ञानिकों की टीम, अधिकारियों की टीम भारत सरकार से जब आप बना लेंगे तो हम भेजेंगे। हर राज्य जो हमें विकसित कृषि संकल्प अभियान के लिए कार्यक्रम देगा तो हर राज्य में हमारे वैज्ञानिकों की टीम, विशेषज्ञों की टीम, अधिकारियों की टीम, प्रगतिशील किसानों की टीम हम निश्चित तौर पर भेजेंगे ताकि केंद्र और राज्य मिलकर इसको आगे बढ़ा सके। तावत् शिवराज सिंह चौहान विशेषतया प्रतिपादितवान् यत् केन्द्र प्रशासनं राज्येषु स्वयोजनाः नैव आरोपयितुम् इच्छति, यतोहि राज्यानां भौगोलिकपरिस्थितयः भिन्नाः भवितुं शक्नुवन्ति। राज्यानि स्वस्वविधानुसारम् 18 विभिन्नासु योजनासु स्वस्मै कामपि योजनां चेतुं शक्नुवन्ति। असम, केरलम, पुदुच्चेरी इत्येतेषु स्थलेषु आयोजयिष्यमाणेभ्यः विधानसभा निर्वाचनेभ्यः सज्जताः अन्तिमचरणे सन्ति। तत्र सुदृढ सुरक्षायाः प्रकल्पपुरस्सरं राज्यत्रये अपि श्वः एकस्मिन्नैव चरणे मतदानं भविष्यति। केन्द्र प्रशासनेन आदेशः प्रदत्तः अस्ति यत् 5 किलो भारयुतस्य वातीन्धनस्य विक्रयणं द्विगुणितं स्यात्। तैल, गैस इत्यादीनाम् अपि प्रदत्तवान् आपूर्तिपरम् एतत् आश्वासनम्। केन्द्रीय संचार मंत्री ज्योतिरादित्य सिंधिया इत्यसौ अंटार्कटिका महाद्वीपे सेवाः प्रदीयमानेन भारतीय प्रेष्य विभागस्य समूहेन समं संवादं समाचरितवान्। अस्य संवादस्य अन्तर्गतम् असौ विश्वस्य हिमाच्छादिते पर्वतकोणे स्वजनान् प्रति इंडिया पोस्ट इत्याख्यस्य भारत प्रेष्य विभागस्य अक्षुण्ण प्रतिबद्धतायाः प्रशंसाम् अकरोत्। एतेन साकमेव केन्द्रीय संचार मंत्री देशस्य प्रथमः संचार मंत्री संजातः, येन भारतीय प्रेष्य विभागस्य समूहेन समं संवादो विहितः। अवधातव्यमस्ति यत् भारतीयां संस्कृतिं वैश्विक स्तरं प्रति संवर्धयितुं प्रसार भारती अथ भारतीय सांस्कृतिक संबंध परिषद इत्येषा महत्वपूर्णं सहमति ज्ञापनपत्रं हस्ताक्षरितवन्तौ। एतस्याः सहमत्याः लक्ष्यं भारतीय कला संगीत रिक्थानां डिजिटल प्लेटफॉर्म टेलीविजन इत्यनयोः माध्यमेन विश्वस्य प्रत्येकस्मिन्नपि कोणे प्रापणम् अस्ति। तावत् दूरदर्शनस्य महानिदेशकः के सतीश नम्बूदिरिपादः प्रोक्तवान् यत् अनेन हि
पदक्षेपेण नवीनं कीर्तिमानं स्थापितं भविष्यति। Any good content being generated by any government, non-governmental, or especially the government institutions, we are the best carriage to reach it across to all the people. And extremely thankful to ICCR for the step that, whatever work, salient and, extremely seminal work that they are doing for the propagation of the country's culture and cultural artists outside the country, we'll be happy to take it to the people within the country in a major way. ICCR इत्येतस्य महानिदेशक पद आसीना के नंदिनी सिंगला इत्येषा अपि संजाता सहमतिम् उभाभ्यां संघटनाभ्यां प्रभावशालिनी इति प्रतिपादितवती। Doordarshan as the biggest network in India with a lot of access into rural India, into various strata of Indian society, is our ideal partner. We are very happy that we are now going to leverage Doordarshan's digital media platforms, social media, because today's youth is connected through those channels. So we are very excited about making all this available to a larger audience in India and abroad through Prasar Bharati and Doordarshan. देहली विश्वविद्यालयस्य शिक्षा विभागस्य प्रज्ञा प्रवाह सेवाज्य संस्थानम् इत्येतस्य अथ युवा देहली इत्येतस्य संयुक्ते तत्त्वावधाने ऐषमः उत्तिष्ठ भारत इत्याख्यस्य कार्यक्रमस्य आयोजनं समाचरितं गतम्। संवाद से समझ की ओर इति विषये आयोजिते एतस्मिन् सम्मेलने शिक्षा जगतः प्रबुद्धाः शिक्षाविदः विचारकाः च सहभागितां कृतवन्तः। कार्यक्रमे यत्र प्राचीनं भारतीय वैज्ञानिक रिक्थम् अभिलक्ष्य चर्चाः समाचरिताः तत्रैव महत्त्वपूर्णानां पुस्तकानां विमोचनम् अपि समाचरितम्। अत्रावसरे आचार्यः मिथिलेश नंदिनी शरणः उक्तवान् यत् भारतीय ज्ञान परंपरा अतीव समृद्धा अवर्तत यत्र विज्ञानस्य गूढरहस्यानि सविस्तरं प्रतिपादितानि। तत्रैव विज्ञान प्रभागस्य अखिल भारतीय संगठन मंत्री डॉक्टर शिवकुमारः शर्मा कथितवान् यत् भारतस्य समृद्ध प्राचीन परंपरा वैज्ञानिक दृष्टिकोणाधारिताः सन्ति। साम्प्रतिके समये एतस्य भारतीय समृद्ध प्राचीन परंपरापरस्य ज्ञानस्य बोधः आवश्यकः अस्ति। अत्र सम्मेलने इंडिया हैबिटेटेड सेंटर इत्येतस्य केन्द्रस्य निदेशकः प्रोफेसर के.जी. सुरेशः उक्तवान् यत् साम्प्रतं कृत्रिम बुद्धिमत्ता प्रायोगकाले भारतीय ज्ञान परंपरायाः ज्ञानं महदावश्यकम्। अवधेयमस्ति यत् एतस्य सम्मेलनस्य मुख्यमुद्देश्यं भारतीय ज्ञान परंपरायाः विज्ञानस्य च मध्ये सेतुनिर्माणेन सहैव विकसित भारतस्य अथ आत्मनिर्भर भारतस्य निर्माणे योगदानाय युवभ्यः प्रेरणाप्रदानम् अवर्तत। पश्चिमैसिया क्षेत्रे शांति सूचना समागता अस्ति तावत् संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः घोषितवान् यत् ईरान देशमालक्ष्य सप्ताहद्वयं यावत् संघर्षपरम् आक्रमणं नैव भविष्यति। अत्रान्तरे राष्ट्रपतिः ट्रम्प इत्येषः उक्तवान् यत् संयुक्त राज्य अमेरिका देशः स्वीयानि सकलान्यपि सैन्यलक्षणानि अवाप्तवान् अथ तेहरान स्थलेन समं वार्ता निर्णायक चक्रे अस्ति। तत्रैव ट्रम्प इत्येतस्य युद्धविराम घोषणायाः पश्चात् ईरान देशेनापि अस्थायी युद्धविराम घोषणा विहिता अस्ति। तेन प्रकाशितं यत् ईरान देशस्य विदेशमन्त्री अपि तत्र उक्तवान् यत् ईरान देशं विरुध्य आक्रमणानि यदि निरुद्धानि भवन्ति तर्हि वयमपि प्रत्युत्तरपरम् आक्रमणं नैव करिष्यामः। तावत् आगामिनं सप्ताहद्वयं यावत् स्ट्रेट ऑफ हॉर्मुज़ इत्याख्यः मार्गः उद्घाटितः भविष्यति। पश्चिमवर्ती विक्षोभस्य कारणात् उत्तरवर्ती भारतं समेत्य देशस्य विभिन्न भागेषु वर्षाः भवन्ति। ऋतुविज्ञान विभागेन आगामिभ्यः 3 दिवसेभ्यः देहली पंजाबोत्तर प्रदेशोत्तराखण्ड मणिपुरेषु विद्युद्योतनेन तीव्रवायुभिश्च पूर्णः झंझावातः स्यात् इति एतदर्थं नारङ्गवर्ण संचेतना प्रकाशिता। अथ अद्य बिहार झारखंड सिक्किम इत्येतेषु अपि झंझावातस्य अनुमतिः व्यक्तीक्रियते। अतः अपरं बृहस्पतिवासरं यावत् असम मेघालय अरुणाचल प्रदेशेष्वपि तीव्र वर्षाणाम् अनुमानं व्यक्तीकृतम् अस्ति। एतद् वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।